पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्ति समन्वितम्। मित्राणि, इदानीं वयं यदा अस्माकं वर्गस्य स्वरसन्धिप्रकरणे स्वरसन्धिविषयः समाप्तः। एवमेवं गतसप्ताहपर्यन्तं वयं व्यञ्जनसन्धिमपि वयं दृष्टवन्तः। इदानीम् एतस्मिन् सन्दर्भे अन्तिमं प्रकरणमस्ति विसर्गसन्धिः इति। तर्हि अद्य वयं विसर्गसन्धिप्रकरणं पश्यामः। विसर्गसन्धिप्रकरणस्य आरम्भे काचित् सूचना अस्ति। एवमस्ति, विसर्गसन्धि अवगमनाय बहुत्र अपवादाः अपि भवन्ति। तस्य अवगमनाय किञ्चित् पाणिनीयसूत्राणाम् अवगमनं बहु आवश्यकमस्ति। परन्तु तद् इदानीं वस्तुतः अस्मिन् सन्दर्भे तु न शक्यते, कारणं तद् आरम्भतः पठनीयमस्ति। इदानीं वयं तु केवलं प्रक्रियादृष्ट्या एव वयं पश्यामः, कथं रूपसिद्धिः भवति इति वयं पश्यामः। तेन कारणेन तत्र किञ्चित् इतस्ततः विषयाः भवन्ति। तेन पूर्णरूपेण विसर्गसन्धिप्रकरणस्य सूत्राणि वस्तुतः अत्र विवृतानि न भवन्ति। कारणं तत्र एकक्षणम् अहं स्क्रीन् शेर् करिष्यामि। एतत् भवन्तः द्रष्टुं शक्नुवन्ति। सिद्धान्तकौमुद्यां विसर्गसन्धिप्रकरणम् इति अस्ति। तत्र एतावन्ति सूत्राणि सन्ति। तद् इदानीं वयं न पश्यामः, कारणं भिन्न यदा किञ्चित् यदा अग्रिमे काले वयं पठितुं शक्नुमः। अत्र एतावन्ति सूत्राणि सन्ति। तद् विहाय पुनः स्वादिसन्धिप्रकरणम् इत्यत्रापि केचन विषयाः तत्रापि भवन्ति। एवम् आहत्य एवं तत्र सन्ति। परन्तु वयं तत् पूर्णं न पश्यामः। वयं साक्षात् इदानीम् एवं कुर्मः। अत्र ये नियमाः सन्ति तत्र विशेषतया अहं तत्र चतुरः नियमान् अहम् अत्र वदामि। तत्र अहं किञ्चित् अपरं दर्शयामि भवतां पुरतः। तत्र एतदस्ति, पश्यतु। अत्र विसर्गसन्धयः इति अस्ति। विसर्गसन्धयः इत्यत्र लोपसन्धिः, उकारादेशसन्धिः, रेफादेशसन्धिः, सकारादेशसन्धिः, जिह्वामूलीयः उबध्मानीयश्च इति अस्ति। एवं पञ्च प्रकाराः भवन्ति तत्र। लोपः, उकारादेशः, रेफादेशः, सकारादेशः, अनन्तरं जिह्वामूलीयः उबध्मानीयश्च इति पञ्च उपविभागाः अत्र विसर्गसन्धयः इत्यत्र सन्ति। एतान् पञ्चविभागान् वयं पश्यामः अत्र। तत्र यत् अनिवार्यमस्ति तत्र नियमान् अपि अहं सूचयिष्यामि। तत्र आदौ वयं सकारः इति विषयः, तत्र सकारादेशसन्धि इति विषयः। अत्र क्रमः किञ्चित् भिन्नः। मम समीपं तत् पीपीटी द्वारा तत्र किञ्चित् भिन्नमस्ति। तर्हि तत्र एतदेव वयं पश्यामः।
सन्धिः इति अस्ति। तत्र विसर्गसन्धिः, तदनन्तरं पुनः तत्र प्रथमः नियमः सकारः इति नियमः। तत्र इदानीं किञ्चित् वयम् इतः गच्छामः, अत्र पश्यामः प्रथमं तत्र कः नियमः भवति इति सकारादेशसन्धि इति अस्ति। पश्यामः तत्र तस्य पश्यतु तत्र तत्र एवमस्ति नियमः। यदा विसर्गात् क घ प भ एतान् वर्जयित्वा अवशिष्टानि कर्कशव्यञ्जनानि कर्कशव्यञ्जनानि इत्युक्ते एतदनुसारं किमनुसारम् अस्माकं पाणिनीय महेश्वरसूत्रानुसारं खर् प्रत्याहारः भवति। खर् प्रत्याहारः तत्र खर् प्रत्याहारस्य वर्णाः तदेव कर्कशव्यञ्जनानि इत्युच्यन्ते। तत्र किं किं त्यक्त्वा क ख प फ एतान् वर्णान् वर्जयित्वा अवशिष्टानि कर्कशव्यञ्जनानि पराणि भवन्ति, तदा विसर्गस्य स्थाने सकारादेशः भवति इति नियमः। तत्र एवं यदा सामान्यः नियमः तत्र वर्णान् वर्धयित्वा अवशिष्टानि कर्कशव्यञ्जनानि पराणि भवन्ति, विसर्गस्य स्थाने सकारादेशः भवति। तत्र पश्यतु विसर्गः इति भवति। यदा विसर्गः अनन्तरं पुनः कर्कशव्यञ्जनं, तर्हि विसर्गस्य स्थाने सकारः भवति, अनन्तरं कर्कशव्यञ्जनं च भवति इति तत्र नियमः। यदा तत्र पश्यतु, यदा वयम् एनिमेशन् पश्यामः कथं तद् भवति इति पश्यतु। हरिः तरति इति अस्ति। तत्र स्वराणां विन्यासः कथं भवति इति पश्यतु। ह अ र इ अनन्तरम् एवं स्वरविन्यासः। तदनन्तरं पुनः तत्र विसर्गस्य स्थाने सकारः आगतः, तथैव तिष्ठति। तर्हि हरिस्तरति इति रूपं भवति। हरिस्तरति इति भवति तत्र। एतदेव तत्र यदा बालः तत्र इति अस्ति, बालः तत्र इत्यत्र कथं भवति? बालः इति विसर्गः, तत्र विसर्गस्य स्थाने सकारः भवति। विसर्गस्य स्थाने सकारः भवति चेत् बालस्तत्र इति। हरिः तरति हरिस्तरति। ततः सूर्यः ततः इति भवति तत्र। ततः इति अनन्तरं पुनः किं भवति? विसर्गः। विसर्गस्य पुनः सूर्यः इत्यस्य सकारः। तर्हि खर् प्रत्याहारे परे इति अस्ति। सकारः अपि खर् प्रत्याहारपर्यन्तं भवति षष्ठस्वरे। तर्हि ततः सूर्यः इति भवति। तत्र किञ्चित् वैकल्पिकनियमः अस्ति, तदेव अहम् उक्तवान्। तद् किञ्चित् भिन्नभिन्ननियमाः तत्र भवन्ति। तत्र सकारादेशसन्धि, तत्र इतोपि सकारादेशः इति, तत्र सकारादेशः प्लस् श्चुत्वम् इति भवति। तत्र कथं भवति? अन्य उदाहरणानि वयं पश्यामः अनन्तरं। तत्र किमस्ति? शिशुः इत्यत्र किं भवति? शिशुः इत्यत्र विसर्गस्य स्थाने सकारः भवति। शिशुः इत्यत्र विसर्गस्य स्थाने शकारः भवति। तदनन्तरं तस्य सकारस्य स्थाने स्तोश्चुनाश्चुः इति सूत्रं नियमं वयं पठितवन्तः। श्चुत्वं भवति, व्यञ्जनसन्धि। तत्र शिशुष्येते इति भवति। शिशु तत्र इत्युक्ते विसर्गस्य स्थाने शकारः आगतः। शकारः साक्षात् शकारः न, प्रथमं सकारः भवति, तदनन्तरं सकारस्य स्थाने पुनः शकारादेशः भवति। एवं शिशुष्येते इति भवति। युवकः चलति इत्यत्र कथं भवति? युवकः इति विसर्गः, तस्य स्थाने सकारादेशः भवति। युवक स चलति, पुनः तस्य सकारस्य स्थाने शकारादेशः भवति। तर्हि युवकश्चलति इति रूपं भवति। एवमेव किं भवति? कृष्णः छात्रः
तत्रापि विसर्गस्य स्थाने सकारः भवति। तर्हि कृष्ण स छात्रः, तदनन्तरं सकारस्य स्थाने शकारः भवति, कृष्णश्छात्रः इति रूपं भवति। एवमेवं सकारादेशः प्लस् ष्टुत्वं, तत्रापि एवमेवं षकारादेशः भवति। तत्र पश्यतु, तत्र उदाहरणं पश्यतु। तत्र डयमानः टिट्टिभः, अस्माकं नियमः किम् आसीत्? तत्र सकारादेशः भवति, विसर्गस्य स्थाने तु सकारः भवति, तदनन्तरं ष्टुत्वं भवति। अर्थात् षकारादेशः भवितुमर्हति अथवा ट ठ ष एतेषु एकः वर्णः भवति। तर्हि तत्र पश्यतु उदाहरणं, डयमानः टिट्टिभः, टिट्टिभः पक्षिविशेषः, डयमानः टिट्टिभः, तत्र कथं भवति? डयमान विसर्गस्य स्थाने सकारः, डयमान स टिट्टिभः, तत्र पुनः सकारस्य स्थाने ष्टुत्वं, षकारादेशः, व्यञ्जनसन्धि, ष्टुत्वसन्धि, तत्र डयमान ष टिट्टिभः, डयमानष्टिट्टिभः इति भवति। एवं धनुः ठङ्कते, धनुः ठङ्कते इति भवति। तत्र विसर्गस्य स्थाने सकारः, धानु स पुनः ठङ्कते, तत्र सकारस्य स्थाने षकारादेशः भवति। तर्हि धनुष्ठङ्कते इति प्रयोगः भवति। हरिः षष्ठः, हरिः षष्ठः, तत्र विसर्गस्य स्थाने सकारः, हरिस् षष्ठः, हरिषष्ठः इति प्रयोगः, हरिषष्ठः इति भवति। गुरुः षष्ठः, गुरु स अनन्तरं सकारस्य स्थाने षकारः, गुरुषष्ठः इति भवति, गुरुषष्ठः इति भवति। तत्र एवं तत्र ष्टुत्वमपि भवितुमर्हति सकारस्य स्थाने, अनन्तरं च्युत्वमपि भवितुमर्हति, ष्टुत्वमपि भवितुमर्हति। तर्हि एवं तद् व्यञ्जनसन्धिः इति तत्र लक्षणानुसारं तदस्माभिः द्रष्टव्यं भवति। एवं यदा अपरः पश्यतु, यदा विसर्गः तदनन्तरं श ष स यदि एतेषु भवति चेत् तत्रापि तत्र पश्यतु सन्धि कथं भवति, ततः सूर्यः, तत्र विसर्गः भवति, तत्र ऑप्शनल भवति, इत्युक्ते ततः सूर्यम् इति अस्ति। तत्र कारणं किं? स श ष स, यदा विसर्गोत्तरं श अनन्तरं ष अनन्तरं स भवति चेत् तत्रत्य सकारादेशः वैकल्पिकः भवति, ऑप्शनल भवति। तेन किं भवति? ततः सूर्यम् इत्यपि रूपं भवति, ततः सूर्यम् इति सूर्यः इति यत् किमपि। पयशीतलम् इत्यत्र पश्यतु, विसर्गः, विसर्गोत्तरं षकारः, विसर्गोत्तरं षकारः, तर्हि तत्रत्य सकारादेशः अपि वैकल्पिकः। पयशीतलम् इति भवति, पयशीतलम् इति प्रकृतिभावः अपि भवति। स्कन्दः षण्मुखः, स्कन्दः षण्मुखः, विसर्गस्य स्थाने सकारः भवति, सकारस्य स्थाने षकारः भवति, तर्हि स्कन्दः षण्मुखः इति एकं रूपं। तत्रापि एवं परे किमस्ति? ष अस्ति इति कृत्वा तत्रापि वैकल्पिकनियमः, स्कन्दः षण्मुखः इति वैकल्पिकः नियमः इति एवमस्ति तत्र। तदनन्तरं पुनः यदा एवं विसर्गः परसवर्णः तस्य स्थाने सकारः इति, इदानीं वयं तत्र किञ्चित् अस्माकं पीपीटी द्वारा पश्यामः। तत्र वयं तत्र एतदेव अस्ति, किञ्चित् इतोपि क घ प खान् वर्जयित्वा, नियमान् सूचयामि, वर्जयित्वा कर्कशव्यञ्जने परे, कर्कशव्यञ्जने परे विसर्गस्य सकारादेशः भवति इति नियमः, विसर्गस्य सकारादेशः भवति इति नियमः। श ष स इत्येतेषु परेषु तु विकल्पेन सकारः भवति। एतदेव वयम् इदानीं दृष्टवन्तः। तर्हि प्रथमनियमः
का खा पा भान् वर्जयित्वा कर्कश व्यञ्जने खरि परे खरि खरि प्रत्याहारे परे विसर्गस्य सकारादेशः भवति। पुनः श श स इत्येतेषु परेषु तु विकल्पेन सकारः भवति इति विषयद्वयम् अस्माभिः इदानीं चर्चितं। तदाधारेण विसर्गः प्लस् कर्कशव्यञ्जनानि स एतद् वयं दृष्टवन्तः। एकवारं पुनः भवताम् अवगमनाय दर्शयामि। बालः तत्र विसर्गस्य स्थाने सकारः, बालस्तत्र इति प्रयोगः, विसर्गस्य स्थाने सकारः। रामः च विसर्गस्य स्थाने सकारः, सकारस्य रामश्च इति भवति, परन्तु सकारस्य स्थाने पुनः शकारः भवति, तर्हि रामश्च इति भवति। तत्र रामश्च इति भवति, तदहं पूर्वं दर्शितवान्। विसर्गस्य स्थाने सकारः भवति, सकारस्य स्थाने श्चुत्वं भवति, श्चुत्वं भवति। कृष्णः छात्रः, कृष्णः छात्रः, विसर्गस्य स्थाने सकारः, कृष्णश्छात्रः, कृष्णश्छात्रः, अनन्तरं सकारस्य स्थाने शकारः भवति, कृष्णश्छात्रः इति भवति। तदपरम् उदाहरणं तद् तत्र यदा वयम् उक्तवन्तः विसर्गस्य स्थाने किं भवति, सकारः भवति, सकारस्य स्थाने पुनः षकारः भवति। दयमानष्टिष्टिभः इति, दयमानष्टिष्टिभः इति उदाहरणं तत्र। यदा तत्र वैकल्पिकं रूपम् एवं भवति, पश्यतु, विसर्गस्य स्थाने विसर्गोत्तरं श ष स यदि भवति तर्हि किं भवति, विसर्गस्य स्थाने सकारः भवति, अन्यथा विसर्गस्य स्थाने विसर्गः एव भवति, अर्थात् वैकल्पिकं रूपं तत्। पयः शीतलम् इति अस्ति, पयः शीतलम् इति अस्ति, तत्र पयः शीतलम् इति भवति। पयः शीतलम् इति अस्ति, तत्र तत्र कश्चन दोषः जातः। पयः शीतलम् इति अस्ति, पयस् शीतलम् इति पयः शीतलं, तत्र सकारः भवति, सकारस्य स्थाने पुनः शकारः भवति, पयः शीतलम् इति रूपं भवति, अन्यथा विसर्गस्य स्थाने विसर्गः एव भवति, पयः शीतलम् इति भवति। श्रीधरः षष्ठः, श्रीधरः षष्ठः कथं भवति, विसर्गस्य स्थाने सकारः, सकारस्य स्थाने किं भवति, शकारः, शकारः भवति खलु, श्रीधरषष्ठः इति भवति, श्रीधरषष्ठः। भक्तः सेवते इति अस्ति, भक्तः सेवते, तत्रापि विसर्गस्य स्थाने सकारः, भक्तः सेवते, भक्तः सेवते इति अस्ति। तत्र जिह्वामूलीयः उबध्मानीयः इति विषयः अस्ति। ततः पूर्वं वयम् एतस्य किञ्चित् उदाहरणानि पश्यामः। एतस्मिन् विषये किञ्चित् पश्यतु। हरिः तरति, एतत् दृष्टम् अस्माभिः, एतत् दृष्टम्। अभ्यासाः सन्ति अत्र, अभ्यासान् कृत्वा अग्रिमप्रकरणं प्रति वयं गच्छामः। पश्यतु, भवन्तः कुर्वन्तु इदानीं, भवन्तः पश्यन्तु किमस्ति। यतः तरुणः इति अस्ति, यतस्तरुणः, ततः तत्र, द्वितीयमस्ति, ततस्तत्र सकारः, कुतः तत्र, कुतस्तत्र इति चतुर्थं भवति। रामः तनयः, अतः तथा, हरीशः तृतीयं,
षस्तु प्रथमं तृतीयं both are same. तत्र तृतीयं महोदय डबल ता अस्ति तृतीये उभयमपि समीचीनमस्ति तत्र परन्तु एतेषां करेक्षन् मध्ये तद् एतेषां कुत्र तस्य घटितमस्ति इति अहं न जानामि वयं कृत्वा पश्यामः करेक्ट् तृतीये तद्वितीय अस्ति अत्र तृतीयं नास्ति खलु न अत्र प्रथममेव त्वरा सूर्यः तेजस्वी चतुर्थं कृष्णः तुरकः द्वितीयं दीर्घं वस्तुतः तत्र मुद्रणदोषः तदेव मुद्रणदोषः करेक्ट् अस्ति नेक्स्ट् अभ्यासः एतस्य सन्धिविच्छेदः स्यात् सन्धिविच्छेदं कुर्मः वयं पश्यतु पठतु अतः चिरन्तनः द्वितीयं अतः चिरन्तनः रैट् नेक्स्ट् प्रथमः अनेकाः तृतीयं तदेव हर्षश्चतुरः सुन्दरः चतुर्थमपि समानमस्ति परन्तु तत्र भेदः कः महोदय सत्यं तत्र कनेक्षन् एतेन सह सम्बन्धः कुत्र पूर्वनिर्धारितः इति तदाधारेण अत्र द्वितीयं शुभः द्वितीयं कृष्णश्च भवन्तः चतुर्थं पञ्चमम् इति वदनात् पूर्वं भवन्तः पदच्छेदं कृत्वा वदतु अग्रे इतोपि एकमस्ति एकः अभ्यासः अत्र अस्ति पश्यामः तदपि तदधिकं नास्ति लघु अस्ति तत्र पश्यतु एकः पठन्तु एकः एकस्वादु न भुञ्जीत नैकस्सप्तेषु एकस्वादु न भुञ्जीत नैकस्सु जागृयात् प्रथमं नैकस्सुप्तेषु जागृयात् एको न गच्छेदध्वानं नैकश्चार्थान् प्रचिन्तयेत् नाधर्मश्चरितो लोके इति अस्ति खलु किं भवति नाधर्मश्चरितो लोके सद्यः गौरिव
शीलावर्तमानः तु वर्तमानस्तु वर्तमानस्तु प्रथमं तृतीयं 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 कर्तृमूलानि कर्तृमूलानि कृन्दति इति एवम् अभ्यासः। तर्हि एतावदस्ति तत्र। इदानीम् एतावदुक्त्वा वयम् अग्रिमम् अस्माकम् एतदस्ति जिह्वामूलसन्धि इति अस्ति। जिह्वामूलीयः उपध्मानीयः एतद् वयं जानीमः। जिह्वामूलीयः इति उपध्मानीयः इति विशेषवर्णाः एतस्य वस्तुतः अयोगवाहाः इत्युच्यन्ते। अयोगवाहाः वयं पूर्वम् एतस्मिन् विषये विवरणं कृतवन्तः, भवन्तः स्मरन्ति। अनुस्वारः, अनुनासिकम्, उपध्मानीयं, जिह्वामूलीयः इत्यादयः वर्णाः अयोगवाहाः इत्युच्यन्ते। किमर्थम् अयोगवाहाः? ते पाणिनीय माहेश्वरसूत्रेषु ते वर्णाः न सन्ति इति कृत्वा। विसर्गः किं किम् अस्ति? अनुनासिकम्, अनुस्वारः, विसर्गः, जिह्वामूलीयः, उपध्मानीयः। एते वर्णाः अयोगवाहाः, न योगं वहन्ति इति अयोगवाहाः। कुत्र न योगं वहन्ति? माहेश्वरसूत्रेषु। माहेश्वरसूत्रेषु जिह्वामूलीयः इति वर्णः नास्ति, उपध्मानीयः वर्णः नास्ति, अनुनासिकः नास्ति, अनुस्वारः नास्ति, विसर्गः नास्ति। तेन एते वर्णाः, परन्तु एते वर्णाः प्रचलन्ति, एते वर्णाः भाषायां सन्ति। तेन कारणेन एते अयोगवाहाः इत्युच्यन्ते। तर्हि कथं भवति? क ख इत्येतयोः परयोः किं भवति? जिह्वामूलीयः। तत्र अनन्तरं प फ इत्येतयोः परयोः उपध्मानीयः। तस्य चिह्नम् अर्धचन्द्र अर्धविसर्गाकृति इत्युच्यते। तत्र एवं भवति। तर्हि यदि तत् चिह्नं तदनन्तरं ककारः खकारः भवति चेत् जिह्वामूलीयः, यदि तत् चिह्नं तदनन्तरं पकारः भकारः भवति चेत् उपध्मानीयः इत्युच्यते। चिह्नमेकमेव, तत्र अनन्तर परवर्णानुसारं तस्य नाम परिवर्तनं भवति। यदि परवर्णः ककारः वा खकारः भवति जिह्वामूलीयः, परवर्णः पकारः वा फकारः भवति तर्हि उपध्मानीयः इति उच्यते। जिह्वामूलीयः इति जिह्वायाः मूलतः यदा उपध्मानीयः अर्ध किं भवति? ध्मा इति भवति तत्र। तद् इतः पूर्वम् अहं यदा स्वरविवरणसन्दर्भे अहम् एतस्य विस्तृतं विवरणं दत्तवान् अस्मि। भवन्तः यदि इदानीं न स्मरन्ति चेत् मम प्रथमदिनस्य वा द्वितीयदिनस्य वर्गस्य वीडियो भवन्तः द्रष्टुं शक्नुवन्ति। तत्र एतस्मिन् विषये अहं सम्यक् विवरणं कृतवान्। तेन इदानीं न विस्तरेण वदामि। तत्र पश्यतु, बालः करोति इति अस्ति। तत्र बालः करोति इति भवति। तत्र तस्मिन् विसर्गस्य स्थाने किं भवति? तत्र विसर्गस्य स्थाने जिह्वामूलीयः भवति। जिह्वामूलीयः भवति। तर्हि कथम् उच्चारणं भवति? बालः करोति, बालः करोति, बालः करोति। तर्हि ह इति तदुच्चारणमस्ति जिह्वामूलीयः। पश्यतु, तद् वस्तुतः सः नियमः वैकल्पिकः नियमः। सः नियमः वैकल्पिकः नियमः। अन्यथा यदि तन्न भवति चेत् किं भवति? बालः करोति इत्येव भवति। बालः करोति इत्येव भवति। अहं किञ्चित् म्यूट् कृतवान् अस्मि। भवन्तः भवताम् इच्छानुसारम् ऑन् कर्तुं शक्नुवन्ति, चिन्ता नास्ति। तस्यापि ध्वनिः आयाति स्म। भवन्तः अन्म्यूट् कर्तुं शक्नुवन्ति, चिन्ता नास्ति, भवतां स्वातन्त्र्यमस्ति। यदा प्रश्न उत्तरकाले भवन्तः अन्म्यूट् कृत्वा वक्तुं शक्नुवन्ति। आं ध्वनिः आयाति इति कृत्वा अहं किञ्चित् म्यूट् कृतवान्। बालः करोति, बालः करोति इति अभवत्। तरुणः खनति, तरुणः खनति, ख भवति। तर्हि तरुणः खनति चेत् तरुणः खनति, तरुणः खनति इति एकं रूपं भवति। अपरं रूपं तरुणः खनति इति रूपद्वयं भवति। यदि ककारः अनन्तरं
खकारः भवति चेत् एवं नियमः। इदानीं जिह्वामूलीयस्य उपध्मानीयस्य उदाहरणम्। उपध्मानीयस्य उदाहरणं तत् कथं भवति इत्युक्ते यदा प विसर्गः प्लस् प अथवा फ, तत्र कृष्णः पिबति, कृष्णः पिबति, तर्हि तत्र किं भवति? कृष्णः पिबति। कृष्णः पिबति तर्हि इति ध्वनिः श्रूयते, स ध्वनिः वस्तुतः उपध्मानीयः। कृष्णः पिबति पिबति एवं तत्रापि वैकल्पिकनियमः, उभयतापि रूपाणि भवन्ति। वृक्षः फलति, वृक्षः फलति, पश्यतु वृक्षः फलति इति रूपं भवति तत्र, तत्र एवम् उभयतापि रूपाणि भवन्ति। तत्र कश्चन नियमाः भवन्ति, तत्र भवतां पुस्तकेपि अयं नियमः अस्ति। क्ष स स इत्येतेषु परेषु विसर्गः एव श्रूयते इति तत्र नियमः। के के? क्ष अनन्तरं स अनन्तरं स इत्येतेषु परेषु विसर्ग एव श्रूयते, न जिह्वामूल्य उपध्मानीयौ न वा सकारः। पश्यतु इति कश्चन नियमः। यदि विसर्गः तदनन्तरं क्ष भवति, तत्रापि ककारः अस्ति आदौ, क्ष इत्यत्र ककारः अस्ति खलु आदौ, तस्मात् तत्र किं भवितुम् अर्हति? जिह्वामूलीयः भवितुम् अर्हति, परन्तु तथा न भवति। स इत्यत्रापि एवं, स इत्यत्रापि एवम्। अनन्तरं न जिह्वामूल्य उपध्मानीयौ स इति परे अस्ति चेत् न सकारः। यथा दशरथः क्षत्रियः, पश्यतु दशरथः क्षत्रियः, तत्र दशरथः इत्यस्मात् विसर्गात् क्षत्रियः इति परे तत्र ककारः अस्ति, परन्तु दशरथ क्षत्रियः इति तत्र जिह्वामूल्यः न भवति, ज्ञातं खलु? तत्र जिह्वामूल्यः न भवति। कुत्र? दशरथ उत्तरं यः विसर्गः अस्ति तस्य विसर्गस्य स्थाने अत्र विसर्गः अस्ति खलु, एतस्य विसर्गस्य स्थाने किं न भवति? जिह्वामूल्यः न भवति। अद्भिः सातम् इति, अद्भिः अत्र विसर्गः सातम् इति अस्ति, सातम् इति, सातम् इत्यत्र तत्र किं न भवति? तत्रापि जिह्वामूल्यः उपध्मानीयः न भवति, जिह्वामूल्यः न उपध्मानीयः न भवति। तत्र एवं नियमः अस्ति। कः सरुः इति अस्ति, कः सरुः, तत्र तकारः भवति, तकारः अस्ति चेत् किं भवितुम् अर्हति? विसर्गस्य स्थाने सकारः भवितुम् अर्हति, परन्तु अत्र सकारः अपि न भवति इति कः सरुः इति। ते सर्वे अर्धम् एव व्यञ्जनं, अर्धानि एव व्यञ्जनानि सन्ति। व्यञ्जनं तु अन्यथापि अर्धमेव अस्ति, न किन्तु व्यञ्जनम् अर्धमात्रिकमेव अस्ति। व्यञ्जनं तेन तत्कारणं न, तद् संयुक्ताक्षरं। द्वितीयः व्यञ्जनः एव अस्ति। सत्यं सत्यं, तत्र व्यञ्जनयोः द्वयोः तस्य संयोगः इत्युच्यते, तत्र संयोगः अस्ति, हलोऽनन्तरसंयोगः इति नियमः। संयोगः अस्ति, संयोगः अस्ति इति कृत्वा तथा न भवति। अपरमपि एकमस्ति, नमस्करोति इत्यस्य। पश्यतु, नमस्करोति इत्यस्य वैशिष्ट्यं तत् त्रिधापि प्रयोक्तुं शक्यते। नमस्करोति, नमः करोति, नमः करोति इति त्रिधापि तस्य प्रयोगः, विशेषप्रयोगाः एते। तेन कारणेन तत्र अहं सूत्रं विना एतद् वदन् अस्मि। सूत्राणि सन्ति एतस्य सर्वेषामपि। पुरस्करोति इति भवति, यदि नमस्करोति इव पुरस्करोति भवति, तर्हि पुरः करोति इत्यादि प्रयोगाः न भवन्ति। पुरस्करोति इत्यत्र पुरस्करोति इत्येव भवति, एकमेव रूपं भवति तत्र। अनन्तरम् एतद् अनन्तर्भूताः, एतस्मिन् न अन्तर्भूताः केचन नियमाः सन्ति। अत्र किमस्ति?
एतत् नियम ओ अत्र अत्र किञ्चित् मुद्रणदोषः जातः तत्र किमस्ति एतत् नियम अनन्तर्भूतः इति अस्ति वस्तुतः अत्र करणीयम् तिरस्करोति क्या भवति वदामि वदामि का भवति एकक्षणं तत्र एतत् रेकार्ड् भवति खलु तर्हि तत्र मुद्रणं करेक्ट् कृत्वा अहम् अग्रे वदामि रैट् एतत् नियम अनन्तर्भूताः केचन सन्ति अर्थात् पूर्वोक्तनियमे न आगच्छति तादृश कश्चन नियमः यदा उदाहरणम् आविष्कृतम् इति अस्ति निष्प्रत्यूहं दुष्कृतम् अयस्पात्रम् अहरहः एते च सिद्धान्तकौमुदी एतस्य किञ्चित् विशेषनियमाः भवन्ति अत्र तेन कारणेन एतस्य एवमेव रूपं भवति आविष्कृतं निष्प्रत्यूहं निः प्रत्यूहं निष्प्रत्यूहं दुः कृतं दुष्कृतं दुर् अयः पात्रम् अयस्पात्रम् अहः अहः अहरहः इत्यादयः एतत् किञ्चित् विशिष्टनियमाः सिद्धान्तकौमुदीतः अवगन्तव्यं भवति अन्यदपि अस्ति किञ्चित् सर्पिष्कुण्डिका इति अस्ति सर्पिष्कुण्डिका इति एकम् उदाहरणम् सर्पिष्कुण्डिका इति अस्ति अनन्तरं पुनः किमस्ति अयस्कारः अयस्कुम्भः अयस्पात्रम् एते च सिद्धान्तकौमुदीतः ज्ञेयाः एते सर्वे नियमाः सिद्धान्तकौमुद्यां प्रतिपादिताः सन्ति तर्हि तावदेव तस्मिन् विषये वक्तव्यमस्ति तदनन्तरं पुनः तावदेव तत्र अधिक उदाहरणानि अत्र न सन्ति भवतां महोदय पृच्छतु निष्कल्मषम् इति अस्ति खलु तदपि तत्रैव अन्तर्भवति निष्कल्मषम् इत्यादिकं तत्रैव भवति कानिचन उदाहरणानि अहं दर्शितवान् तत्र इतोपि सन्ति तत्र नियमाः सन्ति तत्र यदा वयम् अग्रे पठामः कदाचित् यदा तदा एतत् सर्वं पुनः अवगमनाय भवेत् इति पश्यामि अत्र वयं पश्यामः किञ्चित् अत्र कदाचित् इतोपि अन्य उदाहरणानि सन्ति जिह्वामूलीय उपध्मानीयः इति विषयः पश्यतु अत्र भवन्तः इदानीं द्रष्टुं शक्नुवन्ति किञ्चित् शृणुमः वयं जिह्वामूलीय उपध्मानीयादेशः तस्य सूत्रमस्ति एकक्षणं तस्य सूत्रमस्ति कुप्पोः कपौ च इति सिद्धान्तकौमुद्यां सूत्रमस्ति अहं भवते दर्शयामि क्षम्यताम् एकक्षणम् एतदस्ति सूत्रमस्ति कुप्पोः कफौ च इति तस्य उच्चारणं शृणुमः इति तस्य उच्चारणं भवति तस्य उच्चारणमपि किञ्चित् एवमस्ति एकवारं पुनः श्रावयामि किञ्चिदिव भवन्तः श्रोतुं तत्र पश्यतु विसर्गस्य ककारे खकारे परे जिह्वामूलीयः विसर्गः वा भवतः इति तस्य नियमः यदा जिह्वामूल्य उपध्मानीययोः नियमः एषः तत् केवलम् एकवारं दर्शितवान् अग्रे गच्छामः तर्हि पुनः जिह्वामूलीय उपध्मानीयादेशः यदा विसर्गात् वर्णौ परौ भवतः तदा विसर्गस्य स्थाने जिह्वामूलीयः आदेशः विकल्पेन भवति यदा च फ इत्येतौ वर्णौ विसर्गात् परौ भवतः तदा विसर्गस्य स्थाने उपध्मानीयादेशः विकल्पेन भवति जिह्वामूलीय उपध्मानीय सन्धिः अस्तु
अग्रे गच्छामः। तत्र एतत् पश्यतु, तत्र उदाहरणानि यदा वयं पूर्वं दृष्टवन्तः तानि उदाहरणानि अत्रापि सन्ति। एकवारं तस्य एनिमेशन् पश्यामः। बालः करोति, एवं भवति। तत्र इतोपि अन्य उदाहरणानि सन्ति। यदा तरुणः खनति, एतत् सर्वं दृष्टवन्तः वयम्। अनन्तरं कृष्णः पिबति इत्यादि उदाहरणानि दृष्टवन्तः। अन्य उदाहरणानि वयं पश्यामः। अत्र एवम् एतदपि दृष्टम् अस्माभिः। तावदेव एकमेव अस्ति तत्र उदाहरणम्। अभ्यासं कुर्मः। अभ्यासे कदाचित् इतोपि अन्य उदाहरणानि सन्ति, पश्यामः वयं। वैकल्पिकनियमः इति कृत्वा तत्र रूपद्वयं दत्तमस्ति। सम्यक् अवलोकनं कृत्वा अस्माभिः करणीयम्। शिक्षकः पाठयति। चतुर्थं सम्यक् दृष्ट्वा वदन्तु। द्वयं द्रष्टव्यमस्ति, एकं न। शिक्षकः पाठयति, चतुर्थं भवति। आम्, चतुर्थम्। अस्तु। इतः पर्वतः। इतः पर्वतः। तृतीयं कीदृशं? तृतीयं। रैट्, तृतीयं पश्यन्तु। इतः पर्वतः, इतः पर्वतः। ततः पतति। ततः पतति। तृतीयं भवति। ततः पतति, ततः पतति। भवतः परिचयः। भवतः परिचयः। प्रथमः भवतः परिचयः इति भवति। कुतः पाठः। कुतः पाठः। द्वितीयं। रैट्। दीर्घः आदपः। द्वितीयं रैट्। कः परिसरः। कः परिसरः। चतुर्थं कः परिसरः। कः परिसरः। चतुर्थं। रैट्। हर्षः पठति। प्रथममेव। कृष्णः पठः। द्वितीयं। वाचः परिणामः। प्रथमं। रैट्। वाचः परिणामः। अत्र 100 प्राप्तम् अस्माभिः। इदानीं सन्धिच्छेदः। देवः कारुणिकः। चतुर्थं। देवः चतुर्थं। देवः कारुणिकः। रिक्तः कलशः। प्रथमं। वः कीर्तिः। द्वितीयं। सुन्दरः कण्ठः। द्वितीयं। पुनः किमस्ति? दुष्टः कपिः। दुष्टः प्रथमं। केशवः। केशवः। द्वितीयं। कृष्णः कच्छपः। चतुर्थं। चतुर्थं। भगवतः कृपा। अत्रैव कृपा। काकः कृष्णः। रामः तृतीयं। सम्यक्। तदनन्तरं पुनः अग्रे किमस्ति? अग्रे अस्ति वा इति अत्र अस्ति किञ्चित्। एकं सुभाषितमस्ति। प्रथमं सुभाषितं पठन्तु भवन्तः।
काकः काकः कृष्णः कृष्णः काकः कृष्णः कृष्णः वेदः तन्तकाले तन्तकाले सम्प्राप्ते काकः काकः पिकः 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 एवम् एवम् एवं तर्हि वयं अष्टम्यां कक्षायाम् अस्ति तत्र पश्यतु किं काकः कृष्णः काकः कृष्णः तृतीयं द्वितीयं तृतीयं द्वितीयं तृतीयं तृतीयं पुनः इदानीं वेदः वेदः पिककाकयो प्रथमं रैट् काकः काकः तृतीयं तृतीयं तृतीयम् एवम् एवं सत्यम् अग्रिमं श्लोकं पठतु कर्मणा जायते कर्मणा जायते जन्तुः कर्मणैव कर्मणैव विलीयते जन्तुः सुखं दुःखं भयं कर्मणैवाभिपद्यते विलुपद्यते अत्र एकम् एतदस्ति पश्यतु प्रथमं एवम् एवं तत्र एवम् एवम् एतावत्पर्यन्तम् अस्माभिः दृष्टम् इदानीं वयम् अग्रे गच्छामः अग्रिमा इदानीं सन्धिद्वयम् अस्माभिः दृष्टम् रेफः कुत्र रेफादेशः भवति इति विषयः अग्रे रेफः भवति कुत्रचित् रेफः भवति तत्र तत्र कथं भवति पश्यतु आ इत्येतौ वर्जयित्वा स्वराद् परस्य विसर्गस्य स्वरे मृदुव्यञ्जने च अश् प्रत्याहारः अश् अ इ उन् इति आरभ्य कियत्पर्यन्तं जपघटदश् पर्यन्तं तदेव अय्युण् ऋलृक् अयोङ् अयो छायोरट् लण् ञमगण नम जपञ्च घटदश् जपघटदश् इति अश् प्रत्याहारः तदनन्तरं परे रेफादेशः भवति अर्थात् आ इत्येतौ वर्जयित्वा स्वरात् इच् इ उ ऋ ए ओ ऐ औ इच् परस्य विसर्गस्य स्वरे मृदुव्यञ्जने च परे रेफादेशः भवति अनन्तरं कश्चन अन्यः अपि नियमः अस्ति तत्र अव्ययसम्बन्धिनः ऋकारान्तशब्दस्य सम्बोधनसम्बन्धिनश्च किं विसर्गस्य अकारात् आकारात् परस्यापि रेफादेशः भवति अव्ययसम्बन्धिनः ऋकारान्तशब्दस्य सम्बोधनसम्बन्धिनश्च विसर्गस्य अकारात् आकारात् परस्यापि रेफादेशः भवति तत्र अकार आकारवर्जनं नास्ति इत्यर्थः उदाहरणं पश्यामः यदा पश्यतु आ इत्येतौ विनास्वराः अर्थात् एतौ द्वौ त्यक्त्वा आ इति वर्जयित्वा अन्ये स्वराः भवन्ति प्लस् विसर्गः भवति प्लस् स्वरः वा मृदुव्यञ्जनानि भवन्ति तर्हि विसर्गस्य स्थाने एतस्य मध्ये यः विसर्गः भवति तस्य स्थाने रेफः भवति यदा पश्यतु मुनिः इति अस्ति मुनिः इति तर्हि तत्र किं भवति विसर्गस्य स्थाने रेफः भवति विसर्गस्य स्थाने रेफः भवति चेत् मुनिरिति प्रयोगः भवति मुनिरिति इति भवति एवमेव भानुः असौ उकारः उकारानन्तरं विसर्गः विसर्गोत्तरम् अकारः तर्हि किं भवति भानु इति विसर्गस्य स्थाने रेफः भानुरसौ तैः आगतं विसर्गः विसर्गस्य स्थाने रेफः तैरागतं धेनुः गच्छति तत्र किं भवति रेफे धेनुर्गच्छति इति भवति धेनुर्गच्छति एतैः भक्षितं तत्र किं भवति
एतैर्भक्षितम् इति भवति। एतैर्भक्षितम् तत्र किमस्ति? तत्र एतैर्भक्षितं राइट। इतोपि कश्चन नियमः पूर्वम् उक्तः अव्ययसम्बन्धी विसर्गः प्लस स्वराः मृदुव्यञ्जनानि अव्ययसम्बन्धी विसर्गः। यदि अव्ययशब्दः भवति तदनन्तरं विसर्गः भवति, तदनन्तरं स्वरः अथवा मृदुव्यञ्जनानि भवति, तर्हि तस्य विसर्गस्य स्थाने रेफः भवति। तत्र अकारवर्जनं नास्ति, अकारवर्जनं नास्ति। पश्यतु पुनः, पुनः इति अकारः, अकारोत्तरं विसर्गः, पुनः इति अकारः, अकारोत्तर विसर्गः अत्र, परन्तु पुनः इति अव्ययमस्ति। तर्हि कथं भवति? पुनरत्र इति भवति। पुनरत्र इति भवति। वयं जानीमः तत्र पूर्वसूत्रे पूर्वोदाहरणेषु पश्यतु, अत्र कुत्रापि अकारः नास्ति। मुनिः इति इ, भानुः उ, तैः इति ऐ, धेनुः इति उ, एतैः इति ऐ। परन्तु इदानीन्तन उदाहरणे अत्र किमस्ति? अ अस्ति। पश्यतु अत्र अ अस्ति। तस्य भेदः नाम अव्ययः अस्ति सः। तेन कारणेन तत्र अयं नियमः भेदः, नियमे भेदः। प्रातः गच्छति, प्रातः गच्छति, एवं प्रातर्गच्छति, प्रातर्गच्छति इति रूपं भवति। ऋकारान्तशब्दस्य सम्बोधनसम्बन्धी विसर्गः। ऋकारान्तशब्दः तस्य सम्बोधनसम्बन्धी विसर्गः। शब्दः ऋकारान्तः, सम्बोधनसम्बन्धी किं भवति? विसर्गः। तस्मात् स्वरः वा मृदुव्यञ्जनानि भवन्ति चेत् रेफः भवति। यदा पितृ इति ऋकारान्तशब्दः, पितृ, पितृशब्दः ऋकारान्तः, तस्य सम्बोधन हे पितः, हे पितः इति तत्र सम्बोधनसम्बन्धी विसर्गः अस्ति। एषः एषः विसर्गः कीदृशः? सम्बोधनसम्बन्धी विसर्गः। कस्य शब्दस्य? ऋकारान्तशब्दस्य। तर्हि ऋकारान्तशब्दस्य सम्बोधनसम्बन्धी विसर्गः भवति। तस्मात् यदि मृदुव्यञ्जनानि वा अन्य स्वराः भवन्ति तर्हि तत्र रेफः भवति। तर्हि किं रूपं भवति? पितर्वन्दे इति रूपं भवति। पितर्वन्दे इति रूपं भवति। तत्र एवं तस्य रेफनियमाः एवं सन्ति। एवम् अत्र पश्यामः। रेफनियमाः एवं भवन्ति। पश्यतु तत्र रेखादेशसन्धिः अकारम् आकारं च वर्जयित्वा अवशिष्टेभ्यः स्वरेभ्यः परस्य विसर्गस्य स्थाने रेफः आदेशः भवति। स्वरेषु मृदुव्यञ्जनेषु च परेषु इति नियमः। रेफादेशसन्धिः. When visarga is preceded by an vowel other than akara and akara and is followed by any vowel or mridu vyanjana, it is substituted with repha. Repha is nothing but the letter R. Usually, to represent a single letter, the एतस्य उदाहरणं धेनुः गच्छति। अत्र धेनुः इत्यत्र उकारात् परः विसर्गः अस्ति। तस्मात् च परः गच्छति इत्यस्य गकारः अस्ति। गकारश्च मृदुव्यञ्जनम्। सन्धिनियमानुसारेण विसर्गस्य स्थाने रेफादेशः भवति। तेन धेनुर्गच्छति, धेनुर्गच्छति इति रूपं भवति। एवमेव मुनिः इति अत्र इकारात् परः विसर्गः अस्ति। तस्मात् च परः इकारः। एवं च सन्धिनियमानुसारेण अस्तु नाम उदाहरणानि अत्र दृष्टानि वयं जानीमः। अनन्तरम् अत्रापि किञ्चित् अभ्यासं कुर्मः। पश्यतु,
मुनेः आश्रमः मुनेराश्रमः द्वितीयं द्वितीयं सूनुः आह सूनुराः सूनुराः तृतीयं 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 द्वितीयं सूनुः सूनुराः परशुरायुधं आयुधं चतुर्थं परशुरायुधं चतुर्थं तदनन्तरं पुनः अग्रे अस्ति इक्षुः अस्ति प्रथमं शूरस्ति प्रथमं इक्षुरस्ति इक्षुरस्ति प्रथमम् ओके ओ अच्छा तस्य वेणोर्वादकः क्षम्यतां किञ्चित् कुत्रचित् अतिथिराग क्षम्यतां मम किञ्चित् इतः परशुः आयुधं किमासीत् परशुरायुधम् अयं पाणिरयं द्वितीयं कवेः आशयः कवेराशयः श्रीपतिः अस्ति प्रथमम् इक्षुः अस्ति इक्षुः अस्ति सेतुरत्र द्वितीयं कपिराहुः कपिराहुः प्रथमं प्रथमं चतुर्थं मुनेः आश्रमः आश्रमः द्वितीयं द्वितीयं सूनुः तृतीयं सूनुराः तत्र इदानीं एतद् स्प्लिट् जन्यः द्वितीयं रैट् हरिर्गच्छति वायुः ईशोर्गृहीता चतुर्थं तृतीयं किमस्ति पटुर्बालः पटुः बालः वेणोर्वादकः वेणोः वादकः मुरारिर्जितः मुरारिः जितः इति अग्रे पश्यामः अग्रे किमस्ति अत्र एवमस्ति पश्यतु एकवारं श्लोकं पठतु मनस्सत्येन शुध्यति विद्यातपोभ्यां शुध्यति बुद्धिः ज्ञानेन शुध्यति अद्भिः गात्राणि शुध्यन्ति भूतात्मा बुद्धि ज्ञानेन पश्यतु तत्र गात्राणि प्रथमं तृतीयं बुद्धिर्ज्ञानेन द्वितीयं नास्ति कामसमो व्याधिः नास्ति नास्ति ज्ञानात् परं सुखम् चाणक्यनीतिदर्शनम् व्याधिर्नास्ति द्वितीयं
वह्निर्नास्ति वह्निर्नास्ति प्रथमम् वह्निर्नास्ति ज्ञानात् परं सुखम्। एवम् एवम् अस्तु इदानीम् अहं पश्यामि इदानीम् एतेषु इदानीम् अस्माकं रेफादेशसन्धिः सकारादेशसन्धिः जिह्वामूलीय उपध्मानीय सन्धिः इति त्रयम् इदानीम् अत्र समाप्तम्। इतोपि लोपसन्धिः उकारादेशसन्धिः इति अवशिष्यते। तद् वयम् अग्रिमसप्ताहे तत् पुनः वयं समापयामः। इदानीम् अद्य जानामि शीघ्रमेव समयः समाप्तः। अस्तु मङ्गलश्लोकं वदामि। एकक्षणं किञ्चित् एकक्षणं भवन्तः तिष्ठन्तु। एतत् रेकार्डिङ्ग् समाप्य किञ्चित् वक्तुकामः अस्मि। अस्तु प्रथमं मङ्गलश्लोकं वदामि। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।